I'm combining chapters 37 and 38 of Narayanyam, Krishnavataram. सान्द्रानन्दतनो हरे ननुपुरा दैवासुरे सङ्गरे त्वत्कृतापि कर्मशेषवशतो ये तेन याता गतिं तेषां भूतलजन्मनां दितिभुवां भारेण दूरार्दिता भूमिप्राप विरिञ्चमाश्रितपदं देवैपुरैवागतैः हा हा दुर्जन भूरिभारमथितां पाथो निधौ पातुकाम् एतां पालय हन्त मे विवशतां सम्पृच्छ देवानिमान् इत्यादि प्रचुरप्रलापविवशाम् आलोक्य धाता महीं देवानां वदनानि वीक्ष्य परितो दध्यौ भवन्तं हरे ऊचे चाम्बुजभूरमूनैसुरा सत्यं धरित्र्यावचो नन्वस्या भवतां च रक्षणविधौ दक्षो हि लक्ष्मीपतिः सर्वे शर्वपुरःसरा वयमितो गत्वापयो वारिधिं नत्वा तं स्तुमहे जवात् इति ययो साकं तवाकेतनम् ते मुग्धानिलशालिदुग्धजलदेहे तीरं गता सङ्गता यावत् त्वत्पदचिन्तनैकमनसस्तावत् स पातो जभूः त्वद्वाचं हृदये निशम्य सकलान् आनन्दयन् ऊचिवान् आख्यात परमात्मना स्वयमहं वाक्यं तद् आकर्ण्यता जाने दीनदशामहं दिविशदां भूमेश्च भीमैर्नृपैः तक्षेपाय भवामि यादवकुले सोऽहं समग्रात्मना देवा वृष्णिकुले भवन्तु कलया देवाङ्गनाश्चावनौ मत्सेवार्तमिति त्वदीयवचनं पाथो जभूरुचिवान् श्रुत्वा कर्णरसायनं तव वच सर्वेषु निर्वापितस्वान्तेष्वीशगतेषु तावककृपा पीयूषतृप्तात्मसु विख्याते मथुरापुरे किल भवत्सान्निध्य पुण्योत्तरे धन्यां देवकनन्दनाम् उदवहत् राजा सशूरात्मजः उद्वाहावसितौ तदीयसहज कंसोऽथ सम्मानयन् एतौ सूततया गतपथिरथे व्योमोत्थया त्वद्गिरा अस्यास्त्वामतिदुष्टमष्टमसुतो हन्तेति हन्तेरितः सन्त्रासात् स तु हन्तुमन्तिकगतां तन्वीं कृपाणीम् अधात् गृह्णानश्चिकुरेषु तां खलमति शौरेश्चिरं सान्त्वनैः नो मुञ्चन् पुनरात्मजार्पणगिरा प्रीतो तयातो गृहान् आद्यं त्वत्सहजं तथार्पितमपि स्नेहेन नाहन्नसौ दुष्टानाम् अपि देवपुष्टकरुणा दृष्टा हि धीरे कदा तावत् त्वन्मनसैव नारदमुनि प्रोचे स भोजेश्वरं यूयं नन्वसुरासुराश्च यदवो जानासि किं न प्रभो मायावी स हरिर्भवद्वदकृते भावीसुरप्रार्थनात् इत्याकर्ण्य यदून् अदूनुददसौ शौरेश्च सूनून् अहन् प्राप्ते सप्तमगर्भताम् अहिपतौ त्वत्प्रेरणात्मायया नीते माधवरोहिणीं त्वमपि भो सच्चित्सुखैकात्मकः देवक्या जठरं विवेशिथ विभो संस्तूयमानः सुरैः सत्वं कृष्णविधूय रोगपटलीं भक्तिं परां देहि मे नारायण अखिल गुरो भगवन् नमस्ते आनन्दरूप भगवन् अयितेवतारे प्राप्ते प्रदीप्त भवदङ्गनिरीयमाणैः
कान्तिव्रजैरिव घनाघनमण्डलैर्घ्याम् आवृण्वती विरुरुचे किल वर्षवेला आशासु शीतलतरासु पयोदतो यैः आशासिताप्तिविवशेषु च सज्जनेषु नैषा करोदयविदौ निशिमध्यमायां क्लेशापहस्त्रिजगतां त्वम् इहाविरासीः नारायण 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 बाल्यस्पृशापि वपुषा ददुषा विभूतिः उद्यत्किरीटकटकाङ्गदहारभासा शङ्खारिवारिजगदा परिभासितेन मेघासितेन परिलेसितसूतिगेः वक्षस्थली सुखनिलीनविलासि लक्ष्मी मन्दाक्षलक्षितकटाक्षविमोक्षभेदैः तन्मन्दिरस्य खलकंसकृताम् अलक्ष्मीम् उन्मार्जयन्निव विरेजित वासुदेव शौरिस्तु धीरमुनिमण्डलचेतसोऽपि दूरस्थितं वपुरुदीक्ष निजेक्षणाभ्याम् आनन्दबाष्पपुलकोद्गमगद्गदार्द्रः तुष्टावदृष्टिमकरन्दरसम्भवन्तम् देवप्रसीद परपूरुषतापवल्ली निर्लूनिदात्र समनेत्र कलाविलासिन् खेदानपाकुरु कृपा गुरुभिः कटाक्षैः इत्यादितेन मुदितेन चिरं नुतो भूः मात्रा च नेत्रसलिलास्तृतगात्रवल्या स्तोत्रैरभीष्टुतगुणकरुणालयस्त्वं प्राचीनजन्मयुगलं प्रतिबोध्यताभ्यां मातुर्गिरा ददितमानुषबालवेषं त्वत्प्रेरितस्तदनु नन्दतनूजयाते व्यत्यासमारचयितुं सहि शूरसूनुः त्वां हस्तयोरधृतचित्तविधार्यम् आर्यैः अम्भोरुहस्तकलहंसकिशोररम्यं जाता तदा पशुपसद्मनियोगनिद्रा निद्रा विमुद्रितमता कृतपौरलोकं त्वत्प्रेरणात् किमिह चित्रमचेतनैर्यद् द्वारैः स्वयं व्यघटि सङ्घटितैः सुगाढम् शेषेण भूरिफणवारितवारिणाथ स्वैरं प्रदर्शितपथो मणिदीपितेन त्वां धारयन् स खलु धन्यतमप्रथस्ते सोऽयं त्वमीश मम नाशय रोगवेगान् नारायण अखिलगुरो भगवन् नमस्ते।